मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् नायकैकनायकं नाशिते भदैत्यकम् नताशुभाशुनायकं नमामि तं विनायकम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनायकं नमामि तं विनायकम् नेतरादिभीकरं नवोदितकभास्वरं नमत्सुरारिनिर्जरं नतादिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम् महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरे भवक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् नमस्कृतं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् कान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदं तमेव तं विचिन्तयामि सन्ततम् गणेश पञ्चरत्नमादरेण योऽम्बकम् प्रजल्पति प्रभातके हृदिस्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रता समाहितायुरष्टभूतिमभ्युपैति शोचिरा इति श्री परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवतु पूज्यपाद शिष्यस्य
శ్రీశంకర భగవతః కృతౌ గణేశ పంచరత్నం సంపూర్ణం.